नमो हिरण्यबाहवे चैनान्ये दिशाञ्जपतये नमो नमो वृत्तेभ्यो हरिकेशेभ्यः तस्मिञ्जरो यत्कृषीमते पथीनां पतये नमो नमो बभ्रुजाय विम्यादिनेन्यानां पतये नमो नमो वीतिने पुक्तानां पतये नमो नमो भवद्यहेत्यै जगतां पतये नमो नमो रुद्राय ददामिनेत्रेत्राणां पतये नमो नमः सूताय नन्द्याय वनानां पतये नमो नमो तपतये वृत्राणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवत्कदाय उददीनां पतये नमो नमः पूजाय कन्नयते भक्तीनां पतये नमो नमः कृष्णवीराय नामते सर्वनां पतये नमः सहमानाय निव्यादिनां व्यादिनीनां पतये नमो नमः कुकुमाय निजङ्गिने तैरानां पतये नमो नमः ऋतुतिमते तत्कराणां पतये नमो नमो वञ्चते परिवञ्चते तोजूनां पतये नमो नमो गरिजरोजारण्यानां पतये नमो नमः त्रिकाविव्याधिकागं रज्जोमुष्णदां पतये नमो नमो नष्टञ्जरज्जप्रखण्डानां पतये नमो नमो उष्णीजने गिरिजराय कुलुञ्चानां पतये नमो नमः इषुमध्योदन्भाविव्यस्य भो नमः सन्धानेभ्यप्रतिददानेभ्यश्च भो नमो नमः यच्छद्यो विदर्जस्य भो नमो त्यज्यो विद्यन्यश्च भो नमो नमः सीनेभ्यश्चयानेभ्यश्च भो नमो नमः यच्च भो नमो नमः कृष्णभ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यस्तभापतिभ्यश्च भो नमो नमो अश्वेभ्योत्पतिभ्यश्च भो नमः यादिनीभ्यो विविद्यन्तेभ्यश्च भो नमो नमः उगणाभ्यश्च गङ्गदीभ्यश्च भो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च भो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमः गणपतिभ्यश्च भो नमो नमः विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यश्चुल्लकेभ्यश्च भो नमो नमो रथिभ्यो रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः नाभ्यश्चे नादिभ्यश्च भो नमो नमः क्षत्रभ्यस्सङ्ग्रहीतृभ्यश्च भो नमो नमः तक्तभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मादिभ्यश्च भो नमः पुण्यश्चेभ्यो निशालेभ्यश्च भो नमः ईश्वभ्यो धन्वकृभ्यश्च भो नमो मृगयुभ्यश्च निभ्यश्च भो नमः श्वभ्यश्च भो नमः रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च त्रिकण्ठाय च नमः कवर्दिने च व्यक्तकेजाय च नमः सहस्राक्षाय च तदन्वने च नमो गिरिजाय च विष्णाय च नमो मीतोत्तमाय च शुभते च नमो षट्कोय च वामनाय च नमो बृहते च वर्गीयते च नमो वृद्धाय च संवृद्मने च नमो नमः जवैजाय च नमः शीघ्रियाय च शीव्याय च नमः ऊर्म्याय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वट्याय च हल्याय च नमः श्लोक्याय च अवसान्याय च नमो कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आजुजैनाय च आजुरताय च नमः शूराय च पविन्दरे च नमो कवरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्तव्याय च सनत्याय च नमो धृष्णवे च प्रभृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च युतिमते च नमः चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः तृत्याय च वत्याय च नमः काट्याय च नीप्याय च नमः स्तोत्याय च सरत्याय च नमो नाद्याय च वैजन्ताय च नमः कोप्याय च नमो भक्त्याय च मर्त्याय च नमो महेन्द्याय च वद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तवाय च नमस्तोमाय च रुद्राय च नमस्ताम्राय च रुडाय च नमः शङ्गाय च पशुपतये उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो
यो हरिकेशेभ्यो नमद्धाराय नमच्चम्भवे चमयो भवे च नमच्चङ्कराय चमयस्कराय च नमशिवाय च शिवतराय च नमस्तेऽभ्यां नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः धार्याय च लाद्याय च नमश्चप्याय च वेण्याय च नमस्तिगप्याय च प्रभात्याय च नमः हिरण्याय च प्रपत्याय च नमस्तिगं जिलाय च क्षयनाय च नमः कवर्धिने च बुलद्धये च नभोगोज्ञाय च नमस्तल्प्याय च गेज्ञाय च नमः काढ्याय च कक्वरेष्णाय च नमो ओक्रधय्याय च भेट्याय च नमः पागं रजस्याय च नमः चुक्याय च लरित्याय च नमालाप्याय च लप्याय च नमः ओर्व्याय च सौर्व्याय च नमः वर्णचद्याय च नमोपगुरमाणाय चाभिघ्नदे च नमः आप्यतते च प्रकृतते च भक्तिर्गेभ्यो देवोनागं हृदयेभ्यो नमो विकीर्णकेभ्यो उचित्वत्केभ्यो नमः निर्गतेभ्यो नमः मीवत्केभ्यः दरिद्रनीललोकितो येषों पुरुषोणां हेषां वशूनां मभैर्मरोमो येषां कञ्जनाममत याते रुद्रशिवो तनो शिवा विद्वाहवेषजी शिवो रुद्रस्य वेषजी दयानो मृडजीवते इमागं रुद्राय तवते कवर्दिने क्षयद्वीराय प्रभरामे मदे यथा न शमदद्युपते चतुष्पदे विश्वं पुट्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो भजत्कृजद्वीराय नमसा विधेमते यच्चञ्चयोश्चमनुगाय जय पितानदस्यामतवरुद्रप्रणीतौ मानो महान्दमुदमानो अर्भगं मान उक्तं दमुदमान उक्तिदं मानो मदीपितरवोदमादरं प्रियामानत्तरिवो रुद्ररीरिणा मानस्तोकेतनये मान आयुषिमानो घोषमानो अच्चैजुवीरिणः वीरान्मानो रुद्रभामिदो वधेर्हविष्मन्दो नमसा विधेमते आरात्ते गोग्न उदमोरुषण्णे कयद्वीराजसुन्दमस्मेते अस्तो रक्षा च नो अधिगदेव भ्रूक्यता च नच्चर्मयच्चव्युपरिः दुहिश्रुतङ्गत्नसतं युवानं मृगन्न भीममुपात्तमुग्रं मृडाचरित्रे रुद्रस्तवरो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतर्वृणक्तपरिक्वैषस्य दुर्मजिरकायोः अवत्तिरा भगवद्यज्जनिष्वमी त्वत्तोकायतनयाय मृडय नीडोत्तमचिवतमशिवो नत्तुमनाभव परमे वृक्ष आयुधन्निताय कृत्यं वदानाजरविनाकं विप्रदागये यास्ते सहस्रकं हेतयोऽन्यमस्मन्निवबन्धुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासाबीजानामहमपराजीनामुगाकृति सहस्राणि सहस्रजो जय रुद्रादिभूम्याः तेषागुं सहस्रयोधने वधन्वाणि जन्मसि महत्तर्नवेन्दरिक्षे भवादि नीलग्रीवाचदिगण्ढो चर्वो अधः नीलग्रीवाचदिगण्ढादिमगं रुद्रा उपश्रुताः ये वृत्तेरुलस्मिञ्जरो नीलग्रीवा विलोहितोः ये भूतादः मतिपतयो विचिकासङ्कवर्धिनः ये अन्येषु विविध्यन्ति गोत्रेषु भूतो जनान् ये पठाम्बतिरक्तयैलमृदाजप्विदः ये तयर्थानि प्रचरन्ति त्रिगावन्दो निषङ्गिणः य एतावन्तश्च भूयोगं तश्च दियो रुद्रावितस्थिरे येषागुं सहस्रयोधने वधन्वाणि जन्मसि नमो रुद्रेभ्यो जय पृथिव्यां ये अन्तरिक्षे जय दिव्येषामन्नम्बातो वर्षमुषवत्तेभ्यो दशप्राचेर्दश दक्षिणा चेर्दशोति चेर्दशोर्ध्वस्तेभ्यो नमस्ते नमृडयं त्वतेयं विष्णोजन्मोद्वेष्टितं भोजं भेदधामि त्र्यम्बकन्ययो महे सुगन्धिं वट्टिवर्धनं गुरुवारकमिव मन्दरोर्वृत्योर्मुक्तीयमामृतात् अगं सुच्च मे रत्मिच्च मे दोऽप्यच्च मे लिपतिच्च महाभागं सुच्च मे ऐन्दवोऽयवच्च मे मैत्रावरुणश्च महासिनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च महाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मनतुग्रह अतिग्राह्याश्च महान्ध्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयोश्च मे माहेन्द्रश्च महादित्यश्च मे सारस्वतश्च मे भौष्टश्च मे वाग्नीवतश्च मे आदियोधनश्च मे ॐ शान्ति शान्ति शान्तिः गोस्तु बलाय नमः धूपमाग्रापयामि बलप्रचोदनाय नमः दीपं दर्शयामि धूपदीपान्तरमाचमनीयं प्रार्थयामि भोर्भुवस्वः सर्वभूतधर्मराय नमः कदलीफलमहानैवेद्यं निवेदयामि अमृताब्दानं श्रिय आचमनीयं समर्पयामि भोर्भुवस्वः मनोन्मनाय नमः कर्पूरताम्बूलं निवेदयामि समस्तोपचारान् समर्पयामि सद्यो जातं प्रमध्यामि सद्यो जाताय वै नमो नमः
भवे भवेनाति भवे भवस्वमा भवोद्भवाय नमः सर्वाभ्यो देवताभ्यो नमः कर्पूरज्ञानदर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि ओम हर अनेन पूजा विधानेन भगवान सर्वात्मका श्री विजय सुप्रसन्नो वरदो भवतो विजय संरक्ष तदास्तु ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उदोतैषभे नमः नमस्ते अत्तुधन्वने बाहुभ्यामुदते नमः यादैषु शिवतमाशिवं बभूवते तनुः शिवजनव्यायातपदयो नो रुद्रमणया याते रुद्रशिवो तनूरघोरावापकाजिनी तया नत्तनुभवदन्तमयो गिरिजन्धापि च गतीः गिरिशुन्दकर्ते विभक्तत्तवे शिवाङ्गिरित्रतां गुरुमायुगं ते पुरुषं जगत् शिवेन वचतो तो गिरिजोच्च वदामसि यथा तत्तर्वमित्यगतयक्मगं सुमधा असत् अद्यवोचदधिभक्त प्रथमो दैव्यो विषगे अहि गच्छ सर्वः जम्बयन् सर्वः जयदधान्यः असव्यत्ताम्रो अरुणसपप्रस्तमङ्गलः ये चैमागं रुद्रावितो दिक्षुश्रुतो सहस्रसो वैशाखं हेडगीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदैनं भोपादृशन्नतिषण्णतहार्यः उदैनं विश्वभूतानि तदृष्टो मृडयोतिनः अस्तु नीलग्रीवो च सहस्राक्षाय मीढुते अथो ये अस्य तत्त्वानोऽहं देत्यो करन्नमः प्रमुञ्चतन्मनत्वमुपयोरात्मियोर्ज्ञां याच्यते हस्तनिकपरादापगमो भव अवतत्यतरुत्वकं सहस्राक्षजले जुले निषीद्य कल्याणं मुखो शिवो नत्वमना भव वेद्यन्तरोक्तवर्तिनो विजल्यो बाणमागम् उत अनेजन्नस्येजवापुरस्य निशङ्करिः याते हेतर्पीडत्तमहर्ते बभूवते तनुः तयास्मान् विश्वतत्त्वमयक्मया परिभुज नमस्ते अस्त्वाजुधाय तथाच दृष्टवे उपाभ्यापतते नमो बाहुभ्यां तवदन्वने हरिते तन्वनो हैतिरस्मान् वृणक्तु विश्वतः अथो जगदुदित्तवारे अस्मन्निदेहितं नमो हिरण्यमाधवे सेनान्ये दिशां जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यप्रचूनाम् तुषीमदेवतीनां वदये नमो नमो बभ्युजोजविव्याधिनेन्नानां वदये नमो नमो हरिकेशोजोपवीतिने पुट्टानां वदये नमो नमो भवस्य हेत्यै पतये नमो नमो चैत्राणां पतये नमो नमः सूताय हन्द्याय वनानां पतये नमो नमो रोहिताय तपतये वृक्षाणां पतये नमो नमो उत्साणां पतये नमो नमो भवन्तये वारिवत्कृताजौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णभीताय धावते तत्त्वनां पतये नमः सहमानायने व्याधिनीनां पतये नमो नमः ककुवाजनिषङ्गिरे तेनानां पतये नमो नमो विशुधिमते तत्सराणां पतये नमो नमो वन्दते परिवन्दते ताजूनां पतये नमो नमो तरिधरोजारण्यानां पतये नमो नमः त्रिकाविभ्योतिकागुं तद्भ्यो मन्मदां पतये नमो नमो समद्भ्यो नक्तञ्जरद्यप्रगन्धानां पतये उष्णीजने गिरिचराय कुलुञ्जानां पतये नमो नमः सुमद्भ्यो धन्भाविभ्यश्च वो नमो नमः तन्वानेभ्यप्रचिततादेभ्यश्च वो नमो नमः वो नमो नमो आस्यभ्यो विद्यभ्यश्च वो नमो नमः सीनेभ्यश्च यानेभ्यश्च वो नमो नमः जाग्रभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सवभ्यस्तवपतिभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विभिद्यन्तेभ्यश्च वो नमो नमः उगणोभ्यस्त्रगम् अतिभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सवतिभ्यश्च वो नमो नमः प्रदेभ्यो वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महर्षः कुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमस्तेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रभ्यस्सङ्ग्रहीतृभ्यश्च वो नमः तक्षभ्यो रथघारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जश्चेभ्यो निशालेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो
मृगयुभ्यच्च भो नमः पतिभ्यच्च भो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमः नीलग्रीवाय च निकण्ठाय च नमः कवर्धिने च व्युग्धकेशाय च नमः सहस्राय च शततन्वने च नमो गिरिजाय च विट्टाय च नमो मीडोत्तमाय च एतमने च नमो प्रप्पाय च नमो बृहदे च वर्जीयते च नमो वृद्धाय च सम्वृद्धने च नमो प्रथमाय च नमः आजवे च जनाय च नमः चेन्द्रियाय च सेव्याय च नमः और्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीव्याय च नमो ज्येष्ठाय च गृह्णाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगद्याय च बुद्ध्याय च नमः कृतिसर्याय च नभोजाम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नभोवन्याय च कक्याय च नमः आधुजैराय च धुरताय च नभश्चूराय च वविन्दते च नमो वर्मिने च वरोधिने च नमो बिल्मिने च कवचिने च नमः सुतधेनाय च नमो दन्तव्याय च हनज्याय च नमो धृष्टवे च प्रभृजाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे च युतिमते च नमः एकने च वै च युतिने च नमः स्वायुधाय च सुदन्वने च नमः सत्याय च भक्त्याय च नमः धीप्याय च नमः सूर्याय च सरस्याय च नमो नाभ्याय च वै दन्ताय च नमः कोप्याय च वट्याय च नमो वट्याय च वट्याय च नमो मेघ्याय च विद्युत्याय च नमः तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमस्तोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः च मयो भवे च नमः शङ्करोय च मयस्करोय च नमः शिवाय च शिवतराय च नमः श्रीर्भ्याय च गौल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय च नमः तार्याय च लाभ्याय च नमः चत्याय च भेण्याय च नमस्तिकप्याय च प्रभाज्ञाय च नमः हिरण्याय च प्रभत्याय च नमः किगंजिलाय च क्षयनाय च नमः कवर्धिने च बुलन्दये च नमो गोत्याय च देत्याय च नमः काट्याय च कक्वरेध्याय च नमो हृदयाय च नभेभ्याय च नमः पागं सत्याय च रथस्याय च नमः हरिद्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्व्याय च नमः पर्ण्याय च वर्णचन्द्याय च नमो गुरुमाढाय च विघ्नते च प्रख्यते च नमो भक्तिरिकेभ्यो देवानागुन्नतयेभ्यो नमो विच्छीनकेभ्यो नमो विचिन्वक्केभ्यो नमः निर्हतेभ्यो नमः मीवक्केभ्यः द्रापे अन्धसत्पथे दरिद्रन्नीललोहितो एषो वरुणानां हेषां वचूनां मा भैर्मारोमो हेषान्त्यञ्जनामवत् ज्ञातैरुद्रशिवो तनो शिवो विश्वाहवेषजी शिवो रुद्रस्य वेषजीतया नो मृडजीवते इमागं रुद्राय तमसे कवर्तिने क्षयद्वीराय प्रवरामे मदे यथा नश्यमदद्दिवते चतुष्पदे विश्वं पुट्टं ग्रामे अस्मिन्ननातरं मृडानो रुद्रोतनो मयत्कदक्षयद्वीराय नमसा विधेमते यच्चन्द्रयोश्च मनुराय जय पिता ददश्यामतौ रुद्रप्रणीतौ मानो महोन्नमुतमानो अर्भगं मान उक्तं तमुतमान उक्थितं मानोवती पितरम्बोधमाधरं प्रियो मानत्तरिवो रुद्रदीर्षा सौगेतरि हेमानादिमानो घोषमानो अश्वैशरीरिणा धीरोन्मानो रुद्रपामितो मतीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्न उदपूरुरग्ने क्षयद्वीराय सुन्दभस्मेते अस्तो रक्काचरो अधिजदेव भूक्यता च नच्चर्म यच्चद्विपरः सहिस्रतङ्गत्तसंयुवानं मृगन्न भीममुपहन्तमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपबन्धुसेनाः परिणो रुद्रस्य हेतरमृणक्तवरिद्वेषस्य दुर्मतिरघायोः अवद्भिरा भगवद्यस्तनुष्वमीश्वत्सोकायतन्याय मुडय एनोत्तमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निजोय कृत्यम्बतो नाजरविनाकं बिभ्रताकये योस्ते सहस्रकं हेतयोन्यपद्मन्यपबन्धुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भवपराजीनामुखाकृति सहस्राणि सहस्रजो ये रुद्रादिभूम्यां
तेषागं सहस्रयोजने वधन्वानि तन्मसि तस्मिन्वहत्यर्णवे अन्तरिक्षे भवो अधि नीलग्रीवो चिदिगन्धो चर्वादहत्तमाजनाः नीलग्रीवो चिदिगन्धो दिवकं रुद्रापश्रुतोः ये वृत्तेषु सर्पिञ्जरो नीलग्रीवो विलोहितोः ये भूताधामधिपतयो विजिगो सक्कवर्तिनः ये यन्तेषु विविद्यन्ते पोत्रेषु विवतो जनान् ये पठोपतिरक्रयैलभृतो युक्तिदः ये तैर्तानि प्रचरन्ति सुगावन्तो निषङ्गिणः य एतावन्तच्च भूयागं तच्च दिशो रुद्रामितच्चिरे तेषागं सहस्रयोजने बुधन्वानि तन्मसि रुद्रेभ्यो जय पृथिव्यां हे अन्तरिक्षे जय दिव्येषामन्नं वातो वर्षमिषपत्तेभ्यो दश प्राचेर्दश दक्षिणो दश प्रतीचे दीचेर्दशोर्ध्वस्तेभ्यो नमस्ते रोमृयन्तु तेजन्तुष्मो जच्चनोद्वेचितं भोजं भे ददामि त्र्यम्बकं सुगन्धिं पुष्टिवर्धनं गुरुवारकमिव वन्दरोर्वृत्योर्मुक्षीयमामृधात् विद्मश्च मे वर्गच्च मे वेदिश्च मे दिज्ञाच्च मे त्रुतच्च मे च मतोच्च मे उपभवोच्च मे अतिशमने च मे द्रोणकलजच्च मे भोजव्यानि च मे भूतभृच्च महादवनीयच्च महाग्नेयेन्द्रं च मे गृहोच्च मे तदच्च मे पुरोढश्च मे पचतश्च मे वभृतच्च मे सुखाकारच्च मे ॐ ह्यौं दिश्यान्तिभिषेकोऽस्तु बलाय नमः धूपमाग्रापयामि बलप्रमुदराय नमः दीपं दर्शयामि धूपदीपान्तरमाचमनीयं दापयामि भोर्भुवस्सुवः सर्वभूतदमनाय नमः कदलीब्रह्मा नैवेद्यं निवेदयामि अमृतावतारं श्री आचमनीयं दापयामि भोर्भुवस्सुवः मनोन्मनाय नमः कर्पूरताम्बूलं निवेदयामि समस्तोपचारान् समर्पयामि ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः देवताभ्यर्मकर्पूर्णिनान्दशामि आचमनीयं समर्पयामि रक्षां धारयामि ओम हरा अनेन भुजवधानेन भगवान सर्वात्मका श्री भीमस्य प्रभुसनो वर्धो भवतो भीमः संरक्षतो दधातु हर हर नमः पार्वतीपतये हर महादेव வாட்சில் 20 நிமிஷம் பிரேக்கு கரெக்டாக வந்துவிடுங்க 20th மினிட் பார்த்துக்கோங்க உங்கள் வாட்சில் இங்கே வந்துவிடணும் போயிட்டு கஞ்சியெல்லாம் குடிச்சுட்டு சுடு தண்ணியெல்லாம் பிடிச்சின்னு வந்துருங்க